श्रीमन्नारायणीयम् अथ तृतीयस्कन्धः दशमं दशकम् सृष्टिभेदवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धामतामसपदार्थविदानदूनः तेनै त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं श्रीहरिः नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत् आदौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्घ सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृज तपश्चरमङ्गलायेति आचष्टतन् कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीरारदक्ष भगवन् भवदङ्घ्रिदासः श्रीहरिः नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। धर्माधिकान् विसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानुन्नुपायमतदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयन् स्वम् गोविन्दमारुतपुराधिप निरुन्धिरोगान् श्रीहरिः नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।